आरंभ करें धनंजय जी। मेरी आवाज आ रही है आपको? जी आ रही है। आरंभ करें क्या? अभी नहीं। जी जी आ रही है। हाँ, तो धनंजय जी कहाँ हैं? दिल्ली संस्कृत अकादमी पक्षतः समायोजितायाम् अस्यां संस्कृत नवोन्मेषः इति व्याख्यान श्रृंखलायां सर्वेभ्यो नमो नमः। सर्वप्रथमम् अहं प्रार्थये श्री मनोज डिम्बरी महाभागान् यत् सः मङ्गलाचरणेन अस्य कार्यक्रमस्य आरम्भं कुर्यात्। सर्वेभ्यो नमो नमः। गणनाथ सरस्वती रविरुद्र बृहस्पति पंचेतान् सस्मरे नित्यं वेदवाणीं प्रवर्तये। हरिः ओम मा स्वस्ति न इंद्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टानेमि स्वस्ति नो बृहस्पतिर्दधातु बृहत्तसवा मारुताः वृष्णिमातरः शुभञ्जावानो विदधे खुजगमायाः अग्निर्जिह्वा मानवाः शूरचक्षुषो विषवेणो देवा आवसागमन्येह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येम क्षविज्यजतराः स्थिरैरङ्गे तुष्टुवाधुंसस्तनो वृभ्यासे माहि देवाहितं जदायोः शातमिन् नो शारदो अन्तिदेवा जदरा नश्चकरा चरसन् तनो नाम पुतरासो जदरा पितरो भावन्ते मानो मदयारि रेखता युर्गन्तोः आदितिरधो रादितिरन्तरिक्षामादितिर्माता सा पिता सा पुतराः विषवे देवा आदितिः पंचजना आदितिर्जा तामादितिर्जानितवम्मा हरिः ओम। मनोज जी बहुशः धन्यवादाः। अत्यन्तं हर्षपूर्वकं सूचयामि यद् वर्षद्वय पूर्वं कोरोना काले लॉकडाउन कारणात् या संस्कृत नवोन्मेषः इति व्याख्यान श्रृंखला ऑनलाइन माध्यमेन प्रारब्धा अकादम्या सुप्रयासेन सा श्रृंखला अद्यापि निरन्तरं प्रचलति। अस्यां श्रृंखलायां संस्कृतानुरागिणां कृते शोधेच्छु छात्राणां च कृते अनेकान् नवविषयान् अधिकृत्य व्याख्यानानि समायोजितानि। अस्यामेव श्रृंखलायाम् अद्य पश्चिम बंगाले कोलकाता नगरे स्थितस्य रामकृष्ण मिशन आवासीय महाविद्यालयस्य संस्कृत विभागाध्यक्षा डॉक्टर नारायण दास महोदयः
संस्कृते अनुदितं रवीन्द्र साहित्यमिति विषयमधिकृत्य वक्तृरूपेण अत्र विराजन्ते। एतेषां स्वागतं करोमि। अकादमी पक्षतः अभिनन्दनं करोमि। बहुभिः पुरस्कारैः सभाजिताः अनेकेषां ग्रन्थानां च रचयितारः एते रवीन्द्र साहित्यस्य प्रकाण्ड विद्वांसः। बङ्गभाषायां विरचितं रवीन्द्र साहित्यस्य संस्कृते अपि अनुवादः इति तु जिज्ञासा सर्वेषां मनसि वर्तते। एतेषां स्वागतार्थं स्वागत भाषणार्थम् अहम् आमन्त्रये डॉक्टर संजय मणि त्रिपाठी महोदयान्। एते जामिया मिलिया इस्लामिया विश्वविद्यालये प्राध्यापक रूपेण कार्यरताः सन्ति। सर्वेभ्यः नमः। यथा महोदया सूचिता यत्र तत्र महोदया सूचिता यत्र वर्षद्वयं पूर्वम् अयं संस्कृत नवोन्मेषः प्रकल्पः आरब्धः। महोदयाया प्रेरणया एव अयम् अभवत्, प्रचलति अपि। अधुना मम सौभाग्यमिदं यद् आचार्य डॉक्टर नारायण दास महोदयस्य परिचयः कारणीयः। सम्प्रति डॉक्टर नारायण दास महोदयः कोलकाता नगरस्य रामकृष्ण मिशन महाविद्यालये विभागाध्यक्ष पदमलङ्करोति। आचार्यवर्यः तत्र नवाधिक-द्विसहस्रतमे वर्षे महामहिम राष्ट्रपतिना भारत सर्वकारस्य महर्षि बादरायण व्यास सम्मानेन सम्मानितः। आचार्यवर्यः उच्च शिक्षां डॉक्टर हरि सिंह गौड़ विद्यालयात् प्राप्तवान्। आचार्यवर्यस्य अष्टमौलिककृतयः, अष्ट अनूदितकृतयः, 9 शोधग्रन्थाश्च सन्ति। कथासरित् इति अद्वितीया एका षाण्मासिकी संस्कृत कथा पत्रिका अस्ति। पत्रिकायाः महोदयस्य सम्पादकत्वे तत्र सम्पादनम् अभवत्। आचार्य नारायण महोदयः अनेकानां शोधपत्राणां माध्यमेन संस्कृत वाङ्मयस्य विभिन्नान् विषयान् स्पष्टीकृतवान् अस्ति। 28 ग्रन्थानां समीक्षा कृता। 6 अन्ताराष्ट्रीय संगोष्ठीषु 48 जातीय शोध संगोष्ठीषु च सहभागिता कृता अस्ति। महोदयेन मुक्त स्वाध्याय पीठं तत्र राष्ट्रीय संस्कृत संस्थानस्य यद् वर्तते तत्र संस्थानस्य कृते पाठ्यपुस्तकत्रयं महोदयेन लिखितम् अस्ति। देशस्य विभिन्नासु संस्थासु विषय विशेषज्ञरूपेण महत्वपूर्ण योगदानं वर्तते महोदयस्य। दिल्ली संस्कृत अकादम्याः कृते नास्ति तो महोदयायाः अपि हार्दं स्वागतम्। अन्येपि येऽपि अत्र अस्माभिः सह योजिताः सन्ति सर्वेषां कृते हार्दं स्वागतं जहारामि। धन्यवादाः डॉक्टर धनंजय महोदयाः। यथा भवद्भिः उक्तं डॉक्टर दास महोदयः बङ्गभाषायां संस्कृतभाषायां द्वयोपि भाषयोः विद्वांसः सन्ति। अतः संस्कृतस्य कृते एतत् महनीयं कार्यं वर्तते, यतोहि बङ्गभाषायां विरचितं रवीन्द्रसाहित्यं तस्य संस्कृते अपि अनुवादः भवति अस्ति।
एतद् जिज्ञासा सर्वेषां मनसि वर्तते। यतोहि रवीन्द्रसाहित्यं तु अति प्रसिद्धम् अति समृद्धं च वर्तते। भाषा बाधा कारणात् केचन तत् पठितुं तस्य आनन्दं ग्रहीतुं न शक्नुवन्ति। अतः अद्य अस्माकं कृते अत्यन्तं हर्षस्य विषयः यत् एते महोदयाः संस्कृते अनुदितं रवीन्द्रसाहित्यम् इति विषयम् अधिकृत्य अस्मद् मध्ये उपस्थिताः सन्ति। अतः अहं वक्तृणां जिज्ञासूनां च मध्ये चिरं न स्थित्वा प्रार्थये विद्वद्वर्यान् यत् ते स्वव्याख्यानेन सर्वान् कृतार्थान् कुर्वन्तु। श्रूयते? श्रूयते श्रूयते। नमो वाकं ब्रूम नयन रमणीयाय पदयो तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयात्यत्यन्तं जदपि हननाय सुहयते वसूनामीशान प्रमदवनकङ्केलितरवे कदा काले गीताञ्जलिसुललितं संस्कृतमयं कदा मन्दाक्रान्ता स्वरसुमहितं मुक्तमनसा कदा पाठं नटनरचितां रक्तकरवीं रवीन्द्रे काव्ये वै विलसतु चिरं मामकमन। धन्यवादः। सर्वेभ्यः उपस्थिताः जनेभ्यः प्रणतिं विज्ञापयामि। दिल्ली संस्कृत अकाडेम्याः नवीनाः अध्यक्षाः श्रीमन्तः अरुण कुमार झा महोदयाः, अन्ये जे कार्यकर्तारः सन्ति डॉक्टर कान्ता भाटिया महोदयाः, डॉक्टर धनंजय मणि त्रिपाठी महोदयाः, अन्ये जे विद्वांसः उपस्थिताः सन्ति सर्वेभ्यः एकाडेमी कार्यकर्तृभ्यः अहं धन्यवादान् व्याहरामि। मम कृते ते अस्मिन् शुभदिने एकं सुयोगं दत्तवन्तः इति। वस्तुतः अद्य ते दृश्यजवनिका फलकं मध्ये अधिसरणे विराजन्ते बहवः श्रोतारः। सर्वान् वयं द्रष्टुं न शक्नुमः, परन्तु ते सर्वे अस्मान् श्रोतुं शक्नुवन्ति। सर्वेभ्यः अपि अहं धन्यवादान् वितीर्य रवीन्द्र साहित्य विषये बहु वक्तव्यम् अस्ति। तत्तु सामान्येन वक्तव्येन रवीन्द्र साहित्यस्य न्यूनतां वयं केवलं कल्पयामः, यतोहि तादृशस्य विशालस्य साहित्यस्य यदि कोऽपि आजीवनं गवेषणां करोति अलं नास्ति। यदा वयं रवीन्द्र साहित्यस्य विषये आलोचनां कर्तुं गच्छामः तदा बंगे का स्थितिः आसीत् इति अपि विचारणीयम्। बंगे यदा रवीन्द्रनाथस्य लेखनी प्रखरतया प्रचलति, विंश शतकस्य प्रारम्भकाले कलिकता नगरी देशस्य राजधानी आसीत्। विंश शतकस्य प्रारम्भकाले भारतस्य प्राणकेन्द्रम् एव आसीत् कलिकता। अतः इतः प्रकाशितं सर्वम् आभारतं व्याप्नोति स्म। कदाचित् हिन्द्याम् अपि तेषाम् अनुवादः भवति स्म। तदा एव काशी विद्या सुधानिधि, संस्कृत चंद्रिका इत्यादि पत्रिकाः यथा प्रकाशिता भवन्ति स्म। विद्योदय, सुनृतवादिनी इत्यादयः संस्कृत पत्रिका अपि कदाचित् कलिकतातः बहिः, कदाचित् कलिकतातः अनन्तरकाले प्रकाशिताः अभवन्। प्रचुरं मौलिक साहित्यं यथा प्रकाशितं भवति स्म तथा अनुदित साहित्यम् अपि प्रकाशितं भवति स्म इति वयं जानीमः। तस्मिन् समये अस्माकं सांस्कृतिकं केन्द्रम् अपि कलिकता नगरी आसीत्। अतः वयं तस्मिन् समये जे संस्कृति प्रचारकाः, संस्कृत प्रचारकाः, साहित्य प्रचारकाः आसन्, तेषां सर्वेषां कुत्रापि किमपि योगदानं संस्कृतेन कलिकता नगर्या सह वर्तते इति वयं गवेषणया ज्ञातुं शक्नुमः। कलिकता नगर्याः संस्कृतस्य
वा पश्चिमबङ्गस्य बङ्गदेशस्य संस्कृतस्य यत् स्थानम् अस्ति तत् कदाचित् वयं तस्य प्रमाणं प्राप्नुमः चन्द्रगोविनः व्याकरणग्रन्थः प्रकाशितः अस्ति तस्य पञ्चमशतकात् वयं नैरन्तर्येण संस्कृतसाहित्यस्य प्रकाशनं कलिकतायां कथं भवति स्म तत् वयं प्राप्नुमः। एतत् कदाचित् स्वर्णशिखरारूढं भवति यदा लक्ष्मणसेनस्य शासनकाले प्रचलति, एकादशशतकस्य अन्तिमे द्वादशशतकस्य आरम्भे। ततः परं यदा महमदीयाः शासनं कृतवन्तः, आङ्ग्लाः ततः परम् आगतवन्तः, तस्मिन् समये एषा गति काचित् शिथिला जाता, परन्तु अनन्तरकाले तस्य पुनः अप्रतिहता गति पुनः शिखराधिरूढा जाता। वयं तस्मिन् समये जे आगतवन्तः कलकत्ता नगरी मार्गेण, जे कलकत्तायाः पश्चिमबङ्गस्य वङ्गदेशस्य प्रशंसां कृतवन्तः वा कथमपि संयुक्ता सन्ति तेषां यदि नाम केवलम् अहं कथयामि, वेञ्चा विवरणमध्ये वयं प्राप्नुमः। शिलभद्रस्य योगदानं, शान्तिरक्षितस्य श्री चैतन्य महाप्रभोः, ईश्वरचन्द्र विद्यासागरस्य, सर विलियम जोन्स महोदयस्य, सावित्रीबाई फुले महोदयस्य, पंडिता रमाबाई महोदयायाः एवं बहूनां महावीर प्रसाद द्विवेदी महोदयस्य एवं बहूनां वयं सम्पर्कं तदा पश्चिमबङ्गेन सह प्राप्नुमः। संस्कृतं यद्यपि मुख्या भाषा आसीत् तथापि बङ्गभाषा अपि प्रचुर प्रचारः आसीत् तदा बङ्गभाषायाः। तदा एक तमिल कवि कुमार आसान महोदय, सः संस्कृत महाविद्यालय, चेन्नई संस्कृत महाविद्यालये प्रवेशं न प्राप्तवान्, अतः सः कथमपि कलकत्ताम् आगत्य कलकत्ता संस्कृत महाविद्यालये पठितवान्। तेन क्रमेण सः बङ्गभाषाम् अपि किञ्चित् ज्ञातवान्, रवीन्द्रनाथेन सह अपि तस्य सम्पर्कः अभवत्। परवर्ती काले यदा रवीन्द्रनाथ तमिल नगरे आल्वाई आश्रमे गच्छति तदा तस्य स्वागतं करोति कुमार आसान महोदय संस्कृतेन, संस्कृत काव्येन एव तस्य स्वागतं करोति। एवं रवीन्द्रनाथेन सह संस्कृतं यत्र तत्र सुसम्बन्धं वर्तते। तस्मिन् विषये वदामः चेदपि कालः गमिष्यति। यदा डिलीट् उपाधिं प्राप्तवान् ऑक्सफोर्ड विश्वविद्यालयतः रवीन्द्रनाथ महोदय मानद उपाधिं प्राप्तवान्, तदापि सः प्रत्युत्तरेण यद् भाषणं दत्तवान् तत् संस्कृतेन आसीत्। पुनः शान्तिनिकेतने यदा यदा वैदेशिकानां पण्डितानां सम्माननं करोति स्म रवीन्द्रनाथ, तदा अपि सा सभा संस्कृतेन एव प्रचालिता भवति स्म। एवं तस्मिन् यत् वयं पश्यामः चेत् इतिहासं ज्ञातुं शक्नुमः। वारेन् हेस्टिंग्स् महोदय संस्कृतम् एव भारतस्य राजभाषा भवतु इति इच्छति स्म। कदाचित् वयं पुष्टप्रमाणं तस्य न प्राप्नुमः, परन्तु तदा गेजेट् मध्ये तथैव प्रकाशितम् आसीत्। भारतस्य सर्वमपि सर्वोपि शासन संस्कारः संस्कृतानुगुणं, संस्कृत शास्त्रानुगुणं, संस्कृत धर्मशास्त्रानुगुणं भवतु इति तस्य इच्छा आसीत्, आदेशः अपि आसीत्। तस्य अनुरोधेन सर विलियम जोन्स महोदयस्य प्रचेष्टया वा एशियाटिक सोसाइटी गठिता। ततः परं बहुकार्यं सर्वैः मिलित्वा एव वङ्गीयैः पण्डितैः, आङ्ग्लैः पण्डितैः सर्वैः मिलित्वा संस्कृतस्य प्रचुरप्रचाराय कार्यं कृतवन्तः। एकं केवलं तत्र त्रुटितम् आसीत् यत् माध्यमं संस्कृतम् अपगतम् आसीत्, तेन संस्कृतभाषायाः तु क्षति अभवत्, परन्तु प्रचारः अपि अभवत् यदा वैदेशिकभाषया वा अन्यभाषया संस्कृतस्य अनुवादः अभवत्। देवी कुमुदवती 1903, इंदिरा लावण्यमयी
कृष्णकान्तस्य निर्वाणम् इत्यादि उपन्यासाः सर्वे संस्कृतसंज्ञायां प्रकाशिताः आसीत् विंशतिशतकस्य प्रथमशतके एव। रेणुदेव्यादिताः राधा, दुर्गेशनन्दिनी, रजनी, राधाराणी एतत् सर्वं संस्कृत परिषत् पत्रिकायां, संस्कृत साहित्य परिषत् पत्रिकायां प्रकाशिता आसीत् विंशतिशतकस्य तृतीयदशके। एवं कालेन क्षत्रिय इति प्रथमशतके उपन्यासानाम् अनुवाद परंपरा तदा एव आरब्धा आसीत्। संस्कृतेन सह रवीन्द्रनाथस्य कः सम्बन्धः इति यदि अधुना वदामः तर्हि तस्य केवलम् एकं यदि मेघदूतस्य छायां पश्यामः रवीन्द्रकाव्ये तदा वयम् आश्चर्यचकिताः भवामः। ध्वनि तु न श्रूयते। श्रूयते श्रूयते महोदय? इदानीं श्रूयते। वस्तुतः नेटवर्क प्रॉब्लम करोति। अधुना श्रूयते खलु? वदन्तु। अधुना श्रूयते? इदानीं श्रूयते। कालिदासस्य मेघदूतस्य छायायां द्विशताधिकाः कवयः रचिताः केवलं इन्द्रनाथेन। तस्य सर्वेषु निबन्धेषु, प्रबन्धेषु, काव्येषु संस्कृत साहित्यस्य प्रभाव परिलक्ष्यते। 18 वर्षासि रवीन्द्रनाथ तदा सः मेघदूतम् कवितां लिखितवान्। काले मेघदूतम् आश्रित्य सः कथां लिखितवान्, इतोपि कवितां लिखितवान्। नववर्ष इति प्रबन्धे अपि मेघदूतस्य पश्यते। बाजेर् कविति सर भवतां चित्रं न आगच्छति। सर एक बार दोबारा से आप ज्वाइन करेंगे क्या? सर आपका थोड़ा नेटवर्क इशू हो रहा है, आप इसको एक बार पुनः ज्वाइन करेंगे क्या? हाँ ठीक है। हाँ जी, एक बार पुनः करें। अधुना श्रूयते वा? श्रूयते। वस्तुतः अद्य विद्युत् मध्ये गच्छति तदर्थं पुनरपि न श्रूयते। भवन्तः न दृश्यन्ते, न भवतः ध्वनि श्रूयते। सर आपको मेरी आवाज आ रही है? आवाज आ रही है आपकी। हाँ जी, आप बोलिए, अभी आपकी आई है आवाज। आपका वीडियो नहीं आ रहा सर, आपकी आवाज तो आ रही है अभी। सर आप एक बार दोबारा रीजॉइन कर लीजिए प्लीज।
कैसे ये आपका वीडियो शो नहीं हो रहा है सर। सर मीटिंग आईडी से आप पुनः उस पे दोबारा से करिए क्लिक और फिर दोबारा से ज्वाइन करिए। डॉक्टर दास महोदयस्य पक्षतः नेटवर्क समस्या वर्तते। अधुना श्रूयते महोदय? हाँ, श्रूयते, इदानीं श्रूयते, भवन्तः दृश्यन्ते अपि। आम् आम् कष्टं निमित्तम् अहं क्षमां प्रार्थये। यतोहि वात्यासार तु उत्कल राज्ये पतिष्यति वा तत्र अस्ति, परन्तु तस्य प्रभाव पश्चिमबङ्गे अपि दृश्यते। अद्य प्रातः आरभ्य एवं भवति। एवं यदा यदा वयं मेघदूतस्य प्रभावं तस्य पश्यामः, यथा काव्यकवितासु तथैव तस्य प्रबन्धेषु उपनिषदाम् अनन्तरं गीतायाः एवं प्रभावः दृश्यते। वस्तुतः तस्य पितुः या धर्म परंपरा आसीत्, पुनः भातॄणां यथा सिद्धि आसीत्, अस्य सर्वस्यापि प्रभावः रवीन्द्रनाथे दृश्यते। जीवन यदा तस्य ज्येष्ठभ्राता यः आसीत् युगप्रवर्तक मनीषी द्विजेन्द्रनाथ ठाकुर महोदय मेघदूतं बङ्गभाषया पद्यैः अनुवादितवान्। एवं तस्य अन्य एक भ्राता आसीत् बहुभाषाविद् ज्योतीन्द्रनाथ, कालिदासीय रूपकाणां बङ्गभाषानुवादं कृतवान्। अतः शैशवकालात् एव रवीन्द्रनाथस्य परिवारे कालिदासस्य साहित्यं तस्य झङ्कृतम् आसीत्, तस्य प्रभावः अपि रवीन्द्रनाथस्य उपरि आसीत्। अतः यदा वृष्टिः भवति स्म तदा भ्रातरः सर्वे ते कालिदास मेघदूतस्य पाठं कुर्वन्ति स्म, सर्वे मिलित्वा एवं आनन्दं तस्य उपभोगं कुर्वन्ति स्म। जीवनस्मृति इति ग्रन्थे रवीन्द्रनाथ स्वयं लिखति, यस्य संस्कृतानुवादम् अहं वदामि। शैशवे कालिदास श्लोकैर् मम चित्तम् आन्दोलितं, गंगा सैकते मूलाजोड़ स्थितायाम् उद्यानवाटिकायां, तत्र रवीन्द्रनाथस्य गृहम् आसीत्। प्रायशः मेघोदये अग्रजो मे भवनचन्द्रशालायां मेघदूतावृत्तिम् अकरोत्। तस्यार्थ बोधनेन नासीत् मे प्रयोजनम्। तस्यानन्द सन्दोह परिपूर्णानां छन्दसाम् उच्चारणमेव मत्कृते अलम् आसीत्। अथ काले गते यदा कुमारसम्भवस्य अहं पठितवान्, मन्दाकिनी सैकत निर्झराणां बोधामुः कम्पित देवदारु जदवायुरन्मिष्ट मृगैः किरातैरासेव्यते भिन्न शिखण्डि बर्ह इति श्लोक पाठानन्तरं मे मनो नितरां हर्षोत्फुल्लं जातम्। न कश्चित् मयाधिगतो भावार्थ, तथापि केवलं मन्दाकिनी निर्झर कंपित देवदारु इति पदद्वयमेव आवर्जितं मे निखिलं मनः। एवं यदा वयं मेघ पश्यामः, कालिदासात् बहु अग्रे गत आसीत् रवीन्द्रनाथः। पुनः कालिदासं सम्बोध्य एव सः लिखति काव्यानि। एवं सः वदति, मानस कैलास श्रृंगे निर्जन भुवने छिले तुम्ही महिषर मंदिर प्रांगणे, ताहार आपन कवि कवि कालिदास नीलकंठ द्युति सम स्निग्ध नीलाभास
ज्योतिर्मय सप्तर्षिर तपलोकतले चिरस्थिर आषाढ दिन सत्या अहो कविपति शंकर चरित गाने भरिया भुवन अपरम एकम काव्यम एवं तस्य दृश्यते कविवरस्य उद्देश्य कविवर कवे कोनो विष्णु दिवसरे कोनो पुण्य आषाढर प्रथम दिवसे लिखेछिले मेघदूत मेघमंत्र श्लोक विश्वेर विरही जत सकलेर शोक रखिया छे आपनर अंधार स्तरे स्तरे सधन सघन संगीत माझे पुंजीभूत करे ऐसा एक दीर्घा कविता वर्तते मेघदूतम आश्रित्य एवं कतिवारं स मेघदूतम कदा कुमार संभवस्य कदा कदा कस्य कस्य काव्यस्य अनुहरणम् अनुकरणं स्तवनम् अभिनन्दनं कृतवान् इति वयं निश्चप्रचतया वक्तुं न शक्नुमः। द्वितीयतः तस्य प्राचीन साहित्यम् इति यः प्रबन्ध संग्रह ग्रन्थ वर्तते तत्र सर्वमपि संस्कृत साहित्यस्य सह किञ्चित् किञ्चित् समीक्षामपि कृतवान्। वयम् अनुवाद साहित्य विषये किञ्चित् अग्रे गच्छामः प्रकृतम् अनुसरामः एतत् अपि बहु अधिकम् अस्ति। रवीन्द्रनाथेन प्रणीत गीताञ्जलि समग्रे सर ध्वनि न आती सर। न श्रूयते। मैम दोबारा से नेटवर्क इशू के सिग्नल सर आपको हमारी आवाज आ रही है क्या? मैम वो डिस्कनेक्ट हो गए हैं अभी। फोन मिलाओ उनको। महोदय मम ध्वनि श्रूयते न वा? मध्ये मध्ये समस्या भवति। इदानीं श्रूयते। ततःपरि वस्तुतः गीताञ्जले यः बङ्गभाषामय ग्रन्थ वर्तते तस्य यः आङ्ग्लानुवादः वर्तते एतद्वयं भिन्नं वर्तते। तस्य आङ्ग्लानुवादं वयं जानीमः सः गीताञ्जलिग्रन्थ नोबेल् पुरस्कारेण समादितः। परन्तु मूलतः यत् बङ्गभाषामय ग्रन्थः अस्ति तत्र सार्धैकशतं प्रायः कविताः सन्ति। एकस्मिन् एक संकलने ताः कविताः आसन्। परन्तु आङ्ग्लभाषायां यदा अनुवादं कृतवान् रवीन्द्रनाथः तत्र वस्तु गीताञ्जलि नैवेद्यं शिशु खेया गीतिमाल्यं चैताली कल्पना स्वर्णम् उत्सर्ग अचलायतनम् इत्यादिभ्यः काव्यसङ्ग्रहेभ्यः सः प्रमुखां कवितां स्वीकृत्य एकं संग्रहं कृतवान् यस्य अनुवादं सः आङ्ग्लभाषया कृतवान्। अतः यदा वयं अनुवाद विषये पश्यामः जे अवङ्गीयाः जनाः अनुवादं कृतवन्तः ते मुख्यतः आङ्ग्लभाषा लिखित गीताञ्जलि ग्रन्थतः एव अनुवादं कृतवन्तः। परन्तु जे वङ्गीयाः कृतवन्तः ते बङ्गभाषामय गीताञ्जलि ग्रन्थतः एव अनुवादं कृतवन्तः। एतत् स्मरणीयम्।
वयं यदा पश्यामः अधुना रवीन्द्रकाव्यस्य अनुवादविषये अहम् एकां लघ्वीं सूचीं कृतवान्। वस्तुतः वेङ्कटराघवन् महोदय यदा संस्कृतप्रतिभायाः प्रथमोन्मेषः प्रकाशितः 1966 मध्ये, तदा एकां सूचीं कृतवान्। संस्कृतरवीन्द्रम् इति ग्रन्थे संस्कृतप्रतिभायाः प्रथम अङ्के स एव सर्वं तत्र प्रकाशितमासीत्। तदा यावत् अनुदितमासीत् सः तत्र सम्पूर्णतया सूचीं प्रतिपादितवान्। अस्माकं महाविद्यालये वयम् एकां संगोष्ठीं कृतवन्तः 2015 मध्ये। तदा यावत् बहु अनुदितम् अधिकम् आसीत्, तस्य सर्वस्यापि अनुवादं तस्य सर्वस्यापि सूचीं निर्मितवान् तन्मय कुमार भट्टाचार्य महोदय। तदा वयं यदा पश्यामः प्रायशः 70 जनानाम् अनुवादं वयं प्राप्नुमः अधुना रवीन्द्रनाथस्य। तस्य यदि भागं वयं कुर्मः तर्हि एवं भागं भवितुम् अर्हति गीताञ्जलेः अनुवादः वा काव्यानाम् अनुवादः, अनन्तरं गानानाम् अनुवादः, अनन्तरं कवितानाम् अनुवादः, संवादकाव्यानाम् अनुवादः, कथानाम् अनुवादः, प्रबन्धानाम् अनुवादः, नाटकानाम् अनुवादः, एवं भागाः उपभागाः च भवेयुः। सर्वमपि किञ्चित् विस्तारम् अकृत्वा शीघ्रं मुख्यमेव अंशं समुपस्थापयितुम् इच्छामि। गीताञ्जलेः यः प्रथम अनुवादः अभवत्, रवीन्द्रनाथस्य काले एव तस्य अनुवादः आरम्भः आसीत्। पण्डितप्रवरेण अमरेन्द्र मोहन तर्कतीर्थ भट्टाचार्य महोदयेन तस्य गीताञ्जलि इति शीर्षकेन एव सः छन्दोभिः, संस्कृत छन्दोभिः एव गीताञ्जलि ग्रन्थस्य अनुवादं कृतवान्। संस्कृतोपि अधिकं किञ्चित् तस्य स्वारस्यं तत्र अभवत्। अवनमय शिरो मे नाथ ते पादधूलौ, निखिल मदभिमानं मज्जयाश्रु प्रवाहे, करयितुमवमन्ये सोऽहमात्मानमेव, श्रमेभिरभित एवं मामजस्रं हतोऽस्मि, मम नमय शिरस्तन् नाथ कारुण्य सिंधो, निरवधिमभिमानं मज्जयाश्रु प्रवाहे। ऐसा महोदय षड्भिः वाक्ये इत्युक्ते छन्दसः किञ्चित् वर्धनं कृतवान्। अस्माकं तु छन्दनियमे भवति 4 पादाः भवन्ति, यतः षड्भिः पादैः सः एकं श्लोकं विरचय अनुवादं कृतवान्। द्वितीयं यत् भवति, वयं जानीमः यद्यपि कविसार्वभौमस्य रवीन्द्रनाथस्य गीताञ्जलेरनुवादाय 30 अधिकाः कवयः प्रयतिष्यन्ते च बहवः, परन्तु संपूर्ण ग्रन्थस्य अनुवादः केवलं कालीपदेन तर्काचार्येण एव कृतः, यः खलु विश्वभारती ग्रन्थन विभागेन प्रकाशितः वर्तते। मूलगीताञ्जलौ गीतसङ्ख्याः 157 वर्तते। अस्मिन् अनुदितग्रन्थे सा संख्या पूर्णतया रक्षिता अस्ति। मुक्तछन्दसा अयम् अनुवादं कृतवान्। अस्य एतानि काव्यानि 1960 मध्ये प्रकाशितानि आसन्। अधुना पुनः तस्य द्वितीय प्रकाशनम् इत्युक्ते पुनः प्रकाशनम् अभवत् तस्य ग्रन्थस्य। पूर्वं यत् काव्यं मया श्रावितं तस्य बङ्गभाषा एवम् अस्ति। अमार माथा नत करे दाव है तुम्हार चरण धुलार तले, सकल अहंकार है हमार डूबा चोखेर जले, निजेर करिते गौरव दान, निजेर कर कैबली करी अपमान, अपनार सुधु घेरिया घेरिया घुरे मरी पले पले, सकल अहंकार है हमार डूबा चोखेर जले। अस्य अनुवादं यदा पश्यामः तर्काचार्यस्य,
किञ्चित् समञ्जनं वयं कर्तुं शक्नुमः बङ्गभाषया सह। शीर्षं नयनपै तव चरण रेणुतले सकलमहङ्कारं मम मज्जयाखिजले साधयितुं स्वगौरवं दधे सदा स्वपरिभवं केवलमवस्थ्य निजं घूर्णिपतिपले सकलमहङ्कार मम मज्जयाखिजले। एवं षडधिक एकशतात्मक यत् काव्यं भवति पुण्यतीर्थ जागरे धीरे तस्य अनुवाद एवं अस्ति। हेमोर चित्त पुण्यतीर्थे जागरे धीरे एई भारतेर महामानवेर सागर तीरे इति मूलम्। हेम मानस पावन तीर्थे मंदम जागृहिरे एतद् भारत महिमा समन्वित मानव सागर तिले अत्र स्थित्वा प्रसार्य बाहु नरदैवतमभिवन्दे तमोहा छन्द परमानन्दं तद्वन्दनमनुविन्दे। एवं तदा पूर्ण अनुवादम् एषः महोदय कृतवान्। न केवलं एषः गीताञ्जलि अनुवादं कृतवान्, सः गान्धार्य आवेदनं, मेघदूतं, कुमारसम्भवं, शाकुन्तलं, प्राचीनसाहित्यं, तस्य काव्यचिन्ता इति प्रबन्धग्रन्थम् एतत् सर्वमपि सः अनुवादं कृतवान्। अनुवाद अपि अत्युत्तमः वर्तते कालीपदतर्काचार्य महोदयस्य। यतोहि सः स्वयं महाकवि आसीत्, नाटककार आसीत्, पत्रिका संपादक अपि आसीत्। अतः सर्वमपि सुष्ठु सुरक्षितं वर्तते रवीन्द्र साहित्यस्य तस्य अनुवादः। अनन्तरं पुल्लेल श्रीरामचन्द्र महोदय मन्दक्रान्ताभिः तस्य केचन गीतानि अनुदितानि, परन्तु गीताञ्जलि शीर्षकेण एव अयं ग्रन्थः साहित्य अकादेमी द्वारा पूर्वम् अन्यत्र प्रकाशितम् आसीत्, अधुना साहित्य अकादेमी द्वारा प्रकाशितः वर्तते। तस्य एकं पदं वयं द्रष्टुं शक्नुमः। जाने स्वर्शं तव विस्मरणं सर्वगात्रे सुमेत प्राण प्राणपतिदिनमहं पावयामि सदेहम् एतत् सत्यं च तुमसि मयि यत् दीपयेत् ज्ञानदीपं चेतो मेतः कलय विदधे सत्यचिन्ता विदूरम्। गीताञ्जलि हे आंग्ल अनुवादम् अनुसृत्य के रामकृष्ण वारियर महोदयेन गोपाल पिल्लै वर्य महोदयेन अनुवाद साधितम्। तस्य रामकृष्ण वारियर महोदयस्य अनुष्टुप् छन्दसा किञ्चित् उन्नत अनुवाद दृश्यते, यत् खलु चिन्मय मिशन पक्षतः प्रकाशितः वर्तते ग्रन्थः। जत्रास्ति निर्भयं चित्तम् उन्नतं शीर्षकं तथा ज्ञानं स्वतन्त्रमेवास्ति यत्र गार्हिकभित्तिभिः तनुभिः नहि विच्छिन्नं भुवनं खण्डसस्तथा बहिरायाति सत्यस्य गाम्भीर्यात् शब्दसञ्चय। एवं अग्रे वयं पश्यामः चेत् कामिनी कुमार अधिकारी महोदयस्य सिलचरतः तस्य ग्रन्थ प्रकाशितः आसीत् रवीन्द्र शतवार्षिकी समिति पक्षतः 1961 मध्ये ग्रन्थ प्रकाशितः गीताञ्जलि संस्कृतम् इति। एवं एच.बी. चकेरूर् महोदयेन गिर्वाण गीताञ्जलि इति एकः ग्रन्थः प्रकाशितः। अन्य एकः पंडितः आसीत् लक्ष्मीकान्त पञ्चतीर्थ महोदय, रवीन्द्रनाथस्य अनुवादानां संकलनं च कृत्वा प्रकाशितवान् निर्झर शिखरम् इति। हेचित् यत् पूर्वं यत् गीतं तस्य किञ्चित् अनुवादं वयं पश्यामः। हेचित् सुप्त मम जागृहि पुण्यतीर्थे चाद्देह्य भारत महामनुजाब्धि तीरे दण्डायमान इह नौमि मनुष्य देवम् बद्धाञ्जलि स्तुतिमहं करवे तदीयाम्। एवं सः अत्र अस्मिन् संग्रहे प्रार्थना भारत तीर्थं वैराग्यं जलपात्रं स्वप्न कवेरे वयः अनावश्यकं बालिका वधु अभिसार सागरिका उर्वशी इत्यादि काव्यानाम् अनुवादं कृतवान्। 2014 मध्ये साहित्य अकादेमी पक्षतः नगेन्द्रनाथ चक्रवर्तिना अनुदितं काव्य संग्रह काव्यं यत् अस्ति वलागा इति प्रकाशितम् अस्ति। अत्र समाक्षर छन्दसा विषमाक्षर छन्दसा तु लिखिता अनुष्टुप्
काश्चन अनुदिताः सन्ति। रवीन्द्रनाथस्य ये उत्तमाः अनुवादकाः सन्ति तेषु पट्टिकलाल दास महोदय अन्यतम। रवीन्द्र कुसुमाञ्जलि इति खण्डद्वयेन तस्य ग्रन्थ प्रकाशितः आसीत्। पूर्वं तस्य अनुवादः मंजूषा इति पत्रिका मासिक पत्रिका निर्गच्छति स्म क्षितिज चट्टोपाध्यायस्य सम्पादनेन कलकत्तातः। तत्र क्रमशः प्रकाशिताः आसन्। अनन्तरकाले ताः कविताः रवीन्द्र कुसुमाञ्जलि प्रथम भाग द्वितीय भाग इति प्रकाशितः अस्ति। अत्र प्रायशः 50 काव्यानि सन्ति। दिल्ली संस्कृत एकाडेमी अपि अत्र न्यूना नास्ति। दिल्ली संस्कृत एकाडेमी पक्षतः संस्कृत मंजरी पत्रिकायाम् अनन्तरकाले पुस्तकाकारेण प्रकाशिताः सन्ति काव्यानि रवीन्द्रनाथस्य श्री रवीन्द्र काव्य कुसुमाञ्जलि इति, यत्र चतुर्भागैः अयं ग्रन्थः प्रकाशितः अस्ति। प्रथमभागे 24 काव्यानि सन्ति। लघुकाव्यानि आकारदृष्ट्या सन्ति। संवादकाव्यानि अपि सन्ति। कर्णकुन्ती संवादं, प्रस्थानाभिशापं, गान्धार्या निवेदनम्, आवेदनम् इत्यादि। क्षुद्रकाव्यानि शतप्रायानि सन्ति। अत्र रामप्रसन्न भट्टाचार्येण एतानि अनुदितानि सन्ति। द्वितीय भागे अपि सन्ति 29 अनुदितकाव्यानि। विशेषतः कालिदासस्य काव्यानि वा उपजीव्य लिखितानि रवीन्द्रकाव्यानि अत्र प्रकाशितानि सन्ति। तृतीय भागे 30 काव्यानि सन्ति। भारततीर्थं, दुर्भाग्यदेश, भारतलक्ष्मी, बुद्धधर्मोत्सव इत्यादीनि। चतुर्थ भागे अपि अत्र सन्ति 57 काव्यानि। गीताञ्जलितः गीतालितः 10 काव्यानि, गीतिमाल्यतः 10 काव्यानि सन्ति। एतदतिरिच्य अवशिष्टानि अपि 17 काव्यानि अत्र निहितानि सन्ति। तत्र उदाहरणरूपेण द्रष्टुं शक्नुमः। अद्य गन्धविधुर समीरणे कमन्निश्यत् भ्रमामि वने वने, अद्य क्षुब्ध नीलाम्बर मध्ये किमिदं चञ्चलं क्रन्दनं वाद्यते। अद्य चतुर्भागे इदं काव्यं वर्तते। अनेन महोदयेन सर्वाधिकं रवीन्द्र साहित्यम् अन्ववदत् इति प्रतिभाति। यतोहि खण्डचतुष्टयेन बहुनि काव्यानि रवीन्द्रनाथस्य अनुदितानि सन्ति। प्रायशः 400 वा 500 काव्यानि। अनन्तरं संस्कृतं रवीन्द्र संगीतम् इति पुस्तकम् आगच्छति, यत् साहित्य अकाडेम्या पुरस्कृतम् अपि वर्तते। एतत् पुस्तकं दीपक घोष महोदयस्य। सः बहुनि काव्यानि अन्ववदत्, परन्तु तेषु विश्वभारती पक्षतः केवलं 25 काव्यानाम् अनुवादनिमित्तम् अनुमतिं प्राप्तवान्। प्रत्येक काव्यस्य स्वरलिपिं करोति स्म स्वयं रवीन्द्रनाथः। तस्य स्वरलिपिम् अनुसृत्य एतानि काव्यानि अनुदितानि सन्ति। अतः यत् वङ्गीय मूलस्वर अस्ति तेन स्वरेण अपि अस्य गानं वयं कर्तुं शक्नुमः। अस्य सान्द्र मुद्रिका CD अपि लभ्यते, अधुना अपि लभ्यते। ऑनलाइन मध्ये अपि वयं तस्य गानं श्रोतुं शक्नुमः। एतानि गानानि अति प्रसिद्धानि सन्ति। तत्र प्रथम गानम् अस्ति यत् वङ्गभाषया अस्ति। अग्नेर्परशमणि लगाओ प्राणे एवं अस्ति तद् गानं। तस्य समान छन्दसा एव सः अनुवादं कृतवान्। अग्नेश्वर्षमणि लगय प्राणे जीवनं पावय दहनदाने एवं देहं समुद्दोलय त्वं तदेतत् देवालये कुरु दीपं ज्वलतु दीप शिखानि संगाने अग्नेश्वर्षमणि लगय प्राणे जीवनं पावय दहनदाने तमस तनौ तव स्वर्शात् स्फुटतु निशां तारानवा नवा नयन दृष्टिरेतु तममुक्तिं यत्र पतति च पश्यतु प्रभां
ज्वलिता व्यथा मम ऊर्ध्वतानम अग्नेश्वर सवने लगय प्राणे जीवन पावय दहन दाने। वस्तुतः तथा गायक नास्मि अहम्, अतः रवीन्द्रनाथस्य गानं केवलं श्रावयामि इति धिया एव श्रावयामि। इतोपि तस्य काव्यानि बहुभिः अनुदितानि सन्ति। स्फुटतया निखिलेश चक्रवर्ती महोदयेन सीतानाथाचार्य महोदयेन तानि स्फुटतया प्रकाशितानि सन्ति। रवीन्द्र साहित्यस्य अहमध्ये पश्चिमबङ्गस्य लेखकैः काः कथाः लिखिताः इति किञ्चित् अन्वेषणं कृतवान्। तत्र अहम् एकं विचित्रं तथ्यं प्राप्तवान्। एते मौलिककथा तथा अधिकं न लिखितवन्तः। यद्यपि परम्परा संरक्ष्य किञ्चित् किञ्चित् वयं प्राप्नुमः, परन्तु विद्योदय पत्रिकायां प्रबन्धमञ्जरीकारस्य ऋषिकेश भट्टाचार्यस्य अत्युत्तमाः कथा प्रकाशिताः आसन् तदा विंशशतकस्य प्रथमदशके। अनन्तरं काले अधुना तारापद भट्टाचार्यस्य कथाः अतीव्ररीत्या लिखिताः कथाः सर्वेषां प्रशंसापात्रं गताः सन्ति। राकेश दासस्य कथा अपि आगच्छन्ति मध्ये मध्ये। कवीन्द्र कथा कल्लोलिनी इति ग्रन्थे राकेश दासेन सह तन्मय कुमार भट्टाचार्येण सह मिलित्वा मया काश्चन कथा अनुदिताः आसन्। तत्र कारणम् आसीत् रवीन्द्रनाथस्य कथाः सर्वे पठितुम् इच्छन्ति, परन्तु ये वङ्गभाषां न जानन्ति ते हिन्दी अनुवादम् एव धृत्वा पठन्ति। परन्तु बहवः दाक्षिणात्याः वा बहवः संस्कृतपण्डिताः हिन्दीमपि सम्यक् न जानन्ति। अतः अस्माकम् एका प्रचेष्टा आसीत्। अत्र प्रायशः 50 प्रायः कथाः अनुदिताः सन्ति। परन्तु इतः पूर्वं बहुभिः तस्य दीर्घ कथाः अनुदिताः सन्ति। तद् वयं संस्कृत चन्द्रिकायाम् अनन्तरं मञ्जुषायां संस्कृत साहित्य परिषद पत्रिकायां प्राप्नुमः। खित्तीस् चट्टोपाध्याय यथा वैयाकरणः अपि तस्य कथाः बहु सुंदर शैल्या मार्मिक शैल्या वक्तुं शक्यते। संस्कृत मर्यादा युक्त शैल्या सः अन्ववदत्। अनन्तरं अन्ये ये उपन्यासान् बहवः अनुदितवन्तः, कथाः बहु स्वल्पतया एव अनुदिताः आसन्। अतः अत्र वयं तन्मय कुमार भट्टाचार्यस्य यदि पश्यामः किञ्चित् घोड़ाशाल थेके घोड़ा बेडाल हाथीशाल थेके हाथी एतस्य अनुवादम् एवम् अस्ति। अश्वशालातः अश्वाः गजशालातः गजाश्च बहिरानीताः मयूरपक्षी सदृशयानानि यान्ति पङ्क्तिशः। एवम् अनुवादाः आगच्छन्ति। बहुत्र वयम् अक्षरस्य अनुवादं पश्यामः तन्मय कुमार भट्टाचार्य महोदयस्य। सम्बन्ध मिलाइता देखिते गेले वनमाली एवं हिमांशुमाली उभय मामा तो पीयूष तो भाई, सो तो अनेक हिसाब करिया देखिते तबे मिले। तस्य अनुवादम् एवं सः कुटुंब संबंधं मेलयित्वा पश्यामश्चेत् वनमाली हिमांशुमाली चोभौ परस्परं सम्बन्धेन मातुलेय भ्राता पितृस्वस्त्रीय भ्राताश्च भवेताम्। तत्पुनः गणनया महता प्रयासेन वा स च सम्बन्धः प्रतिष्ठितः स्यात्। एवं पाणि पादपथः रथयात्रा एकादृष्टि अप्सरसः परिचय व्यवधानम्। मैथिली भाषातः
अनन्तरम् ओडिया भाषातः काश्चन कथा मया अनुदिताः सन्ति। तस्मिन् क्रमे रवीन्द्रनाथस्य लघुतमसङ्ग्रहः आसीत् लिपिका इति, सः सङ्ग्रहः मया अनुदितः। संस्कृतभारतीपक्षतः अयं सङ्ग्रहः प्रकाशितः अस्ति। षष्ठीतन्त्रम् इति ग्रन्थः वर्तते क्षितिश्चन्द्र चट्टोपाध्यायस्य, यत्र रवीन्द्रनाथस्य अनुदिताः कथाः पुनः तस्य मौलिककथाः अपि अत्र एकत्र एव प्रकाशिताः सन्ति। अनन्तरं यदा वयं पश्यामः तदा आगच्छति नाटकानि। रवीन्द्रनाटकानि तु उत्तमानि एव सन्ति। तान् बहवः किञ्चित् स्वरुच्या अनुवादं कृतवन्तः। ध्यानेश नारायण चक्रवर्ती महोदयेन तस्य नाटकत्रयम् अनुदितं। वार्तागृहं, रक्तकरवी, अनन्तरं मुक्तधारा इति नाटकत्रयं। वेंकट राघव महोदयेन तस्य वाल्मीकि प्रतिभा नाट्यपूजा इति नाटकद्वयम् अनुवादितम्। अनन्तरं के.टी. पाण्डुरङ्गे महोदय रवीन्द्ररूपकाणि इति शीर्षकेण प्रकाशितं यत् पुस्तकम् अस्ति, तत्र तेषां नाटकचतुष्टयम् अनुदितम् अस्ति। वनमाली विश्वाल महोदयेन तस्य डाकघर इति नाटकस्य अनुवादं कृतवान् पत्रालय शीर्षकेण। वार्तागृहम् इति शीर्षकेण तद् पूर्वं प्रकाशितम् आसीत् ध्यानस नारायण चक्रवर्ती महोदयेन। अस्य नाटकस्य नामकरणस्य गूढतात्पर्यं किमपि अस्ति। वार्तागृहं भवति विश्वजगत्, वार्तापत्रं वा भवति तस्य सौन्दर्यमयी वार्ता, ऋतूनां परिवर्तनम् अत्र पत्रवाहकः अस्ति। अत्र वार्तावाहकानां नामकरणात् अत्र स्पष्टं भवति यत् बादल शरत् इति ये तत्र सन्ति वार्तावाहकाः, तेषां नाम एवमेव अस्ति। नाटके अमलः मानवात्मनः प्रतीकं वर्तते। सदा मुक्तस्वरूपः मानवात्मा सामूहिकभावेन बद्ध भवतु नाम सदा मुक्तेः आनन्दम् इच्छति। विश्वस्मिन् विश्वे किरणकेन परिभ्रमणम् इच्छति, नव देशान् द्रष्टुम् इच्छति, अर्थात् मानवात्मा विश्वात्मना मिलितुम् इच्छति इति नाटकस्य एतत् मूल सार वर्तते। के.टी. पाण्डुरङ्गे महोदयस्य ग्रन्थे नृपमहिषी इति रूपकम् अस्ति। कृष्णाचार्येण इदम् अनुदितं वर्तते। नृपः विक्रमः स्वभार्यायाः सौन्दर्यपाशबद्धः भूत्वा स्वकर्तव्यं विस्मरन् विलासमयं जीवनं यापयति। तदा महिषी राजानं स्वकर्तव्यपालनाय बहुधा प्रेरयति। इदं मूलतथ्यं वर्तते अस्य नाटकस्य। वनमाली विश्वालेन डाकघर इति रूपकम् अनुदितम्। अत्र वयं यथा दृष्टवन्तः लघुबालकः अमलगुप्तः अत्र कथानायकः वर्तते। सः व्याधिना पीडिता बहिर्गमनार्थम् अनुमतिं न प्राप्नोति, गृहाभ्यन्तरे एव बन्दी भवति सर्वदा। परन्तु तस्य बाल्ये चापल्यं तं भृशं पीडयति। अनन्तरं अन्तिमे सः यदा चिकित्सकः आगच्छति, सुधा च पुष्पाणि नीत्वा आगच्छति, तदा तु सः सुप्तः आसीत्। परन्तु सा सुप्तिः तस्य अन्तिमा एव सुप्तिः आसीत् वा एवं साधारणी सुप्तिः आसीत्, तत् नाटककारः न प्रकाशयति। मुक्तधारा इति तस्य अपरा एका नाटिका वर्तते, यत्र द बेस्ट ऑफ हिज ड्रामा इति एडवर्ड महोदयेन वदति। पर्वतधारायाः मुक्तधारा इत्यस्याः अनुसरणेन भवति नाटकस्य नाम। वस्तुतः तत्र तस्मिन् समये यन्त्र साम्राज्यस्य यत् प्रसारः अभवत् तस्य विरोधात्मकम् इदं भवति नाटकं। पार्वत्यप्रदेशः भवति उत्तरकूटः, तत्र उत्तरभैरवमन्दिरं प्रति प्रसारितः भवति पन्था। विदुने गगनमार्गे कस्यचित् अभ्र भेदि लघुयन्त्रस्य शीर्षदेशः सन्दृश्यते। ततः चापरस्यां दिशि दृश्यते भैरवमन्दिरशिखरस्य कुशलम्। उभयविध यन्त्र स्पृहयन्तः सन्ति ये जनाः एवं ये वनवासिनः सन्ति, तेषां मध्ये अत्र विरोधः दृश्यते। वनवासिनः स्वजलधारां मुक्तां कर्तुं प्रयतन्ते एवं अन्ततो सफला भवन्ति। रवीन्द्र नाटकेषु गानानि अत्युत्तमानि भवन्ति, अतः मध्ये मध्ये उत्तमं ज्ञानं योजयति। केचन वङ्ग्य कथा नाटककाराः सन्ति ये रवीन्द्रनाथस्य
मौलिककथाः मौलिकनाटकम् अपि संस्कृतरूपं दत्तवन्तः। तेषु नित्यानन्द मुखोपाध्याय महोदय विख्यातः अस्ति। तस्य संस्कृत मौलिक रवीन्द्र नाटक संकलनम् इति ग्रन्थे रासमणि चेले फेल पुत्रयज्ञ इत्यादि कथा क्रमशः नाटकरूपेण प्रकाशिताः सन्ति। एवं रवीन्द्रनाथस्य विषये बहु अधिकं यदा जानीमः तदा वयं एतदपि स्वीकुर्मः यत् तत्र पत्रिकाणाम् अपि योगदानं बहु अस्ति। केन्द्र साहित्य अकादेमी आदि संस्थाः अनुदित साहित्यम् अपि सृजनकालानन्तरं स्वीकृत्य बहुमानं पुरस्कृतवन्तः। परन्तु परस्पर संवादाभावात् स्वस्थ समीक्षा भावात् वा तत्तत् अनुदितं साहित्यं सीदति कपाटिकासु। भारतीय भाषाभ्यः तथा विश्वभाषाभ्यः कदा किं किं संस्कृते अनुदितम् इति ज्ञानं सुकरं नास्ति। तेषां संग्रहाणां प्राप्तिरपि सुशक्या नास्ति। अतः समकालिक साहित्यात् यावत् लब्धं तावदेवात्र यदि कोऽपि संग्रहं करोति तर्हि बहु सौविध्यं भवति। शतसहस्रं ग्रन्थाः अनुदिताः अभवन् भविष्यन्ति च, परन्तु तेषां साधुकाव्यनिवेशनं समीक्षणं संरक्षणं च आवश्यकम् अस्ति। यदि सर्वेषां यदि काचित् संस्था दिल्ली संस्कृत अकादेमी केन्द्र साहित्य अकादेमी यथा समृद्धा संस्थाः सन्ति ताः यदि एकवारम् ऑनलाइन मध्ये स्थापयन्ति तर्हि बहुनाम् उपकारः भविष्यति इति अस्माकं प्रार्थना। संस्कृत भारती दृग्भारती कथा भारती इत्यादि संस्थाः स्व जालपुटे प्रचुरं साहित्यं संरक्षणं कुर्वन्तु। यथा संस्कृत सन्देशस्य सर्वाः अपि प्रतयः अधुना जालपुटे लभ्यन्ते। नो चेत् अनन्तरकाले आभारतं मटाट्यं कृत्वा अपि वयं किमपि न प्राप्स्यामः। यथा अधुना संस्कृतचन्द्रिकायाः प्रत्ययः न दृश्यन्ते। एवं अन्यासु अपि भाषासु प्रचुरं साहित्यम् अनुदितं भवति, परन्तु परस्पर संवादाभावात् स्वस्थ समीक्षणाभावात् वा तत्तत् अनुदितं साहित्यं सीदति कपाटिकासु। भारतीय अतः वयम् एतत् वक्तुं शक्नुमः यत् रवीन्द्र साहित्यम् अपि अधुना यदि एतावत् पर्यन्तं वयं प्राप्तवन्तः सामान्य अनुसन्धानेन, यदि इतोपि किञ्चित् अधिकं वयं अनुसरणं कुर्मः अनुसन्धानं कुर्मः तर्हि इतोपि बहु साहित्यं कदाचित् अनुदितं स्यात् तदा तदा प्रान्तेषु, परन्तु तत् कुत्रापि नष्टम् असुरक्षितं वा जातम् अस्ति इति वयं जानीमः। अतः वयं तस्य अपि कथं संरक्षणं भवेत् पुनः प्रकाशनं भवेत् तदर्थं यत्नं कुर्मः इति इच्छामः। अन्ते रवीन्द्रनाथस्य पंक्तयः पुनः पुनः आवर्तन्ते। छोटो प्राण छोटो व्यथा छोटो छोटो दुख कथा नितांतई सहज सरल सहस विस्मृति राशि प्रत्यह जटे से भासी चारी दुचारिटी अश्रुजल नाई वर्णनार छटा घटनार घन घटा तत्व नाही उपदेश अंतरे सांग करी मय हवे शेष होइले नास्यस लघ्यां प्राणः लघ्यस्य पीडा लघुखोदंता रुजव सहजा विस्मृति संप्लवते त्रिचतुरा निरकणः नहि वर्णन छटा घटना घन घटा न तत्त्वं न च दीर्घोपदेशः अतृप्तिश्च हृदये शिष्यते नीत्वाप्यन्तं हस्यति समाप्तमपि शिष्यते हि किञ्चित्। अयम् अनुवादः राकेश दासस्य। वयम् अपि समयानुरोधेन स्वक्तव्यम् उपसंहरामः। अन्तिमे वयं साहित्य अकादेम्याः अध्यक्षवर्येभ्यः अरुण कुमार झा वर्येभ्यः तथा अद्यतन संचालिकाभ्यः कांता भाटिया महोदयाभ्यः अनन्तरं डॉक्टर धनंजय मणि त्रिपाठी महोदयेभ्यः एवं च जूम मीट फलक अस्मिन् वैश्विक फलके संयुक्ताः सर्वे अपि श्रोतारः मम धन्यवादः पात्रं भूताः सन्ति। वयं सर्वेभ्यः पौनपुन्येन अस्माकं धन्यवादान् वितरामः। पुनश्च भूयोऽपि नमो नमस्ते इति गीतोक्तिं श्रुत्वा विरमामः विस्तरात्। सर्वेभ्यः पौनपुन्येन धन्यवादाः। यत्
बहुकालं विद्युतिनीं पीडाम् अपि सोढ्वा माम् एतावत् कालपर्यन्तं सोढवन्तः। अनन्तरं एकाडेमी एतादृशीम् एकां व्याख्यानमालाम् आयोजयति। उत्तमेषु अवसरेषु अद्य यथा रवीन्द्रजयन्ती अवसरे रवीन्द्रनाथस्य व्याख्यानं जातम् एवं बहुकालेभ्यः दिल्ली संस्कृत एकाडेमी एवं कार्यक्रमः आयोजयति। पुस्तकानां प्रकाशने अपि प्रकाशनसाहाय्यं करोति, पुरस्कारान् अपि प्रयच्छति, बहु प्रोत्साहयति। एषा अपि संस्था इतोपि दीर्घजीविनी, इतोपि प्रोत्साहदायिनी भवतु। विश्वम् अस्याः संस्थायाः गौरवं प्रसरि सरतु इत्युक्त्वा विरमामि विस्तरात्। धन्यवादः। जयतु संस्कृतं, जयतु भारत। बहुशः धन्यवादाः। यथा मया पूर्वमेव उक्तमासीत् यत् भवतः व्याख्यानं शोधकर्तॄणां छात्राणां कृते विदुषां कृते अत्यन्तोपयोगी भविष्यति। एतत् तु अस्माभिः श्रुतमेव। संस्कृते रवीन्द्र साहित्यस्य अनुवादः भवता अस्मत् समक्षे प्रस्तुतं। न केवलं श्रवण माध्यमेन अपितु गायन माध्यमेन अपि भवता अत्यन्तं मधुरया गिरया पद्यानां गायनेन एतत् स्पष्टीकृतं यत् रवीन्द्र साहित्यं संस्कृते अनुदितं अत्यन्तं छन्दोबद्धरीतिना अपि संस्कृते अनुदितमस्ति। एतदर्थं बहुशः धन्यवादाः। अपि च भवता व्याख्यानेन वयं ज्ञातवन्तः यत् रवीन्द्रनाथस्य परिवारे संस्कृतस्य कालिदासस्य काव्यानां महता अत्यन्तं महत्वपूर्णं स्थानमासीत्। गीतायाः उपनिषदां सर्वेषामेव ग्रन्थानां ज्ञानम् उपलभ्य एव तैः स्वकाव्यानि रचितानि। उपन्यासेषु कवितासु कालिदासस्य काव्यस्य प्रभावः भवद्भिः प्रतिपादितः, श्रावितश्च। एतदर्थं वयं सर्वे कृतार्थाः स्मः। इदानीं तेषां काव्यानाम् अनुवादः यत् प्राप्यते तदुपरि शोधकार्यं भवेत् इति मम महती जिज्ञासा वर्तते। बहुभिः रचितानि काव्यानि रवीन्द्रकाव्यान् अधिकृत्य, अतः एतत् तु शोधविषयः, अनुसन्धानविषयः अस्ति यत् तेषां तुलना भवेत्, तदुपरि शोधकार्यं च स्यात्। भवतां व्याख्यानम् अत्यन्तम् उपयोगी, महत्वपूर्णं, रोचकं च आसीत्। पुनः अकादमी पक्षतः अहं भवतां धन्यवादं करोमि। सञ्चालकानां सर्वेषां धन्यवादं करोमि। विशेषरूपेण दिल्ली संस्कृत अकादम्या सचिवानां धन्यवादं करोमि, यतो तेषाम् एव प्रयासेन एतादृश व्याख्यानम् अस्माभिः अपि श्रुतं। अन्ते अहं पुनः सर्वेषां दर्शकानां, अकादम्याः सदस्यानां, नवनिर्वाचित अकादमी सदस्यानाम् अपि धन्यवादं, स्वागतं च करोमि। अस्य कार्यक्रमस्य अन्ते शान्तिपाठः भविष्यति, अतः अहं प्रार्थये मनोज डिम्बरी महोदयाय यत् ते शान्तिपाठं कृत्वा अस्य कार्यक्रमस्य अन्तं कुरु। हरिः ओम द्योः शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापा शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुण शांति शांतिरेव शांति श्यामा शांतिरेधि। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। सर्वे
भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति सुशांतिर्भवतु। सर्वेषां पुनः पुण्येन धन्यवादाः। धन्यवाद। नमो नमः।